ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलायतनो हरे सर्वमंगलमांगल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यंबके गौरी नारायणे नमोस्तुते आचम्याम ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः हस्तौ प्रक्षालनं गोविंदाय नमो नमः ओम य पवित्रः पवित्रो वा सर्वावस्थांगदोऽपि वा यः स्मरेत् पुण्डरीकाक्षं सवायाभ्यन्तरः सुधि ओम पुण्डरीकाक्ष पुनादो पुण्डरीकाक्ष पुनादो पुनादु पुण्डरीकाक्षः स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टानेभिः स्वस्ति नो बृहस्पतिर्दधातो द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोघदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वज्ञो शान्तिः शान्तिरेव शान्तिः सा वा शान्तिरेधि जतो यतः समीहसे ततो नो अभयं गुरो सन्नः गुरुप्रजाभ्यो भयं नः पशुभ्यः सुशान्तिर्भवतो श्रीमन्महागणाधिपतये नमः विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवम् वंदे काशीं गुहां गंगां भवानी मणिकर्णिकां वक्रतुंड महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं गुरुमे देवा सर्वकार्येषु सर्वदा विनायकं गुरुं भानुर्ब्रह्म विष्णुर्महेश्वरान् सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये धर्मकामार्थसिद्धये सिद्धिबुद्धिसहिताय स्वस्ति श्रीमन्महागणाधिपतये नमः संकल्पः हस्ते जलाक्षतभुजपाणिं गृहीत्वा संकल्पं स्मरेयुः ॐ तिथि विष्णुस्तथा वारं नक्षत्रं विष्णुरेव च योगस्याकरणं चैव सर्वं विष्णुमयं जगत ॐ विष्णुरविष्णुरविष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञः प्रवर्तमानस्याद्य श्रीब्राह्मणो निये द्वितीयप्रारथे श्रीस्वीतवाराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलिप्रथमचरणे जम्बुद्वीपे भरतखण्डे भारतवर्षे आर्याव्रते गदीशान्तर्गते अविमुक्तवाराणसी क्षेत्रे आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्टकविराजिते भागीरथ्याः उत्तरवाहिन्याः पश्चिमे दिग्भागे प्रभवादिषष्ठी संवत्सराणाम मध्ये पिङ्गलनामाब्दसंवत्सरे श्रीसूर्ये सोम्यायणीयाम्यगूलः ग्रीष्मऋतौ मासानां मासोत्तमे मासे महामाङ्गल्यप्रदमासे शुभे ज्येष्ठमासे शुक्ले पक्षे शुक्लपक्षीया अद्य द्वादश्यायां महापर्वण पुण्यतिथौ भौमवासराणविदायां शुभनक्षत्रे शुभयोगे शुभकरणे शुभचन्द्रे शुभसूर्ये शेषे शुग्रहेषु यथा यथा राशियस्थानैस्थितेषु सत्सु एवं ग्रह गुणगणविशेषणविशिष्टायां वेलायां शुभपुण्यतिथौ गोत्रनामः समस्तदेशवासिनां प्रतिनिधिभूतोऽहम् आत्मनः श्रुतिस्मृतिपुराणोक्त वेदोक्तशास्त्रोक्त पुण्यफल्य प्राप्त्यरथम शरीरे आरोग्यता प्राप्त्यरथम सर्वत्र यश विजय कीर्तिलाभादि प्राप्त्यरथम विशेषतः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मां कश्चित् दुःखभाग् भवेत् इति कामनयाः श्रीगङ्गादेवी सुप्रसन्नार्थं च अद्य बहुभिः ब्राह्मणैः सह मातेश्वरि गङ्गादेवी पूजनम् अहं करिष्ये तत्रादौ निर्विघ्नतासनसिद्ध्यर्थम् आदौ गणेशयम्बिकयोः स्मरणं च करिष्ये ॐ मङ्गलानां द्वा गणपति गुंहवामहे प्रियाणां द्वा प्रियपदि गुंहवामहे निधीनां द्वा निधिपदि गुंहवामहे
गर्भसो मम आहमजानी गर्भदम त्वमजासि गर्भदम अम्बे अम्बिके बालिके नमानयति कश्चन सस्य स्वगः सुभद्रिकाम् कम्बेलवासिनीम् ध्यायि ध्यानम् समर्पयामि श्रीगणेशाम्बिकाभ्याम् नमः मातेश्वरि गङ्गादेवी पूजनम् अथ ध्यानम् नमो देव्यै महादेव्यै शिवायै सततम् नमः नमः प्रकृत्यै भद्राय निहता प्रणता स्मताम् ध्यायि ध्यानम् समर्पयामि मातेश्वरि गङ्गादेव्यै नमः एतानि पाद्यम् अर्घ्यम् मुखे आत्मनियम् सर्वाङ्गे स्नानीयम् जलम् समर्पयामि यथ पयस्नानम् ॐ पयः पृथिव्यां पयवो खादेघुपय दिव्यन्तरिक्षे पयो धाः पयस्वदेः प्रदिशः सन्तु मह्यम् पयस्नानम् समर्पयामि मातेश्वरि गङ्गादिव्यै नमः पयस्नानम् ते सुद्योदकस्नानम् ॐ देवस्य द्वासविदुः प्रसवे श्रृणोर् बाहुभ्यां पूष्णो हस्ताभ्याम् सुद्योदकस्नानीयम् जलम् समर्पयामि मातेश्वरि गङ्गादिव्यै नमः गन्धाक्षतपुष्पाणि ॐ गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करेषणीम् ईश्वरीम् सर्वभूतानाम् दामिहोभवये श्रियाम् अक्षण्णमीमदम् दशवप्रिया अधूखदा स्तोखद स्वभाणवो विप्राणविष्ठयामदि जोजानविन्द्रदे हरे ओखदेः प्रतिमो दधवम् पुक्पवदेः प्रसुवरेः अथवा इव सजद्वरेर्भेरुदा पारयिष्वः काण्डात् काण्डात् प्ररोहन्ति परुघः परुघस्परे एवाणो दुर्भे व्रदनुसहद्रेण सदेन च नमो विल्मिने जगवदिने च नमो बर्मिने च बरुधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च इदम् विस्तुर्विजग्रमेत्रे धानि दधे पदम् समूढमस्य वाग्मु सूरे स्वाहा गन्धाक्षतपुष्पाणिम् दुर्वाङ्गुराणि बिल्वपत्राणि वा तुलसीदलाणिम् समर्पयामि मातेश्वरि गङ्गादिव्यै नमः ॐ अहिरिव भोगैः व्रजेति बाहुञ्जाय हेतिम्बरिबाधमाणः हस्तगणो विश्वाभयुणानि विद्वान् पुमान् पुमाग्गुसम्बरिवादुभिस्वदः सिन्धोरिव प्राध्वणे सुधनासोपा